ॐ श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धोरत्। अब जो है भगवान गणेश जी का षोडशोपचार पूजन प्रारंभ करेंगे। भगवान का प्रेम पूर्वक ध्यान करेंगे, हाथ में पुष्प ले लेंगे। ॐ श्वेताङ्गं श्वेतवस्त्रं सितकुसुमगणैः पूजितं श्वेतगन्धैः क्षीराब्धो रत्नदीपैः सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टां भयधृतिविशदं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नम्। ॐ भूर्भुवः श्रीमन्महागणाधिपते नमो नमः। ध्यायामि, ध्यानार्थे पुष्पम समर्पयामि। अब इस प्रकार से भगवान का आह्वान करेंगे अक्षत लेकर के। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिर्गुं सर्पादस्पृतवात्यतिष्ठद्दशाङ्गुलम्। ॐ भूर्भुवः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपते नमो नमः। आवाहनं समर्पयामि, आवाहनार्थे अक्षतान् समर्पयामि। आसनम, भगवान को आसन प्रदान करेंगे। ॐ पुरुष एवेदग्मो सर्वञ्जद्भूतं च वाव्यम् उतामृततवस्येशानो जदन्नेनातिरोहति। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपते नमो नमः। आसनं समर्पयामि, आसनार्थे देवानां स्वपात्रे संस्थाप्य। भगवान का हमने ध्यान किया, भगवान का हमने आह्वान किया, मतलब भगवान को इनविटेशन दिया है। भगवान को अपन ने बैठने के लिए पुष्प का आसन प्रदान किया है पात्र में। अब जो है भगवान के ऊपर चार बार जल चढ़ाया जाएगा। पहली बार जो जल चढ़ाएंगे, पैर धुलाने की भावना से जल चढ़ाया जाएगा। दूसरी बार भगवान के हाथ धुलाने की भावना से जल चढ़ाया जाएगा। तीसरी बार भगवान के मुख पे में जल पिलाने की भावना से जल चढ़ाया जाएगा और चौथी बार भगवान को स्नान कराने की भावना से जल चढ़ाया जाएगा। तो आप भावना करेंगे कि हम भी बैठ करके वहीं उसी प्रकार से पूजन कर रहे हैं, भगवान के उपचार हो रहे हैं, उस प्रकार से भगवान का स्मरण करें। ॐ एतावानस्य महिमा त्वज्जायांश्च पूरुषः पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवि। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। पादयोर्पाद्यं समर्पयामि, हस्तयोः अर्घ्यम्। ॐ त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहा भवत् पुनः ततोऽभ्युध्वं व्यक्रामत्सा शनानशने अभि। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। हस्तयोरर्घ्यं समर्पयामि। ॐ इमं मे वरुण श्रुधि हवमधिया च मृडय त्वामवस्युराचके। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। सर्वाङ्गे स्नानीयं जलं समर्पयामि, सर्वाङ्गे स्नानीयम्। ॐ तस्माद्यज्ञात् सर्वभूताः संभृतं मृगराज्यं पशु संशगरेर्वायव्यानारण्याग्राम्यश्च जे। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। सर्वाङ्गे स्नानीयं जलं समर्पयामि। पंचामृत, ततः पृथक पंचामृत स्नानम। अब जो है भगवान को पंचामृत से स्नान कराएंगे। पंचामृत में पांच प्रकार की वस्तुएं होती है: दूध, दही, घी, शक्कर और शहद। इनसे मिला करके पंचामृत बनाया जाता है। सर्वप्रथम हम दूध से भगवान को पयः से स्नान कराएंगे, मतलब दूध से। ॐ पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम्। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। पयस्नानं समर्पयामि, पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि, शुद्धाङ्गाचमनीयं जलं समर्पयामि। ततः दधि स्नानम, भगवान को दही से स्नान कराएंगे। ओम दधिक्रामणो अकारिगञ्जिष्णोर्षुसिद्वाजिनः सुरभिनो मुखाकर्प्रण आयुग्मुखितारिगत। ओम। भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। दधिस्नानं समर्पयामि। दधिस्नानान्तेन शुद्धोदकस्नानं समर्पयामि। शुद्धांगाचमनीयं समर्पयामि। ततः घृतस्नानं, भगवान को घी का लेपन करेंगे, घी से स्नान करेंगे। ओम घृतं घृतपावानः पिबद्वसंवसा पावानः पिबतान्तरिक्षस्य हविरस्वाहा। दिशः प्रदिश आदिशोऽभ्यदिश उद्दिशो दिग्भ्यः स्वाहा। ओम भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन्महागणाधिपतये नमः। घृतस्नानं समर्पयामि। घृतस्नानान्तेन शुद्धोदकस्नानं समर्पयामि। शुद्धांगाचमनीयं जलं समर्पयामि। भगवान को शहद से स्नान कराएंगे। ॐ मधुपाता हृदायते मधुप्रचरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः। मधुनक्तमुदोघसो मधुमत्पार्थिवघोरजः मधुद्यौरस्तु नः पिता मधुमान्वस्पतिर्मधुमाँ असु सूर्यः माध्वीर्गावो भवन्तु नः। भूर्भुवः सिद्धिबुद्धि सहित श्रीमन्महागणाधिपतये नमः। मधुस्नानं समर्पयामि। मधुस्नानान्तेन शुद्धोदकस्नानं समर्पयामि। शुद्धांगाचमनीयं जलं समर्पयामि। भगवान को शर्करा से, भगवान को शक्कर से स्नान कराएंगे। ओम अपाग्गुरसमुद्वयसगोसूर्जे सन्दगो समाहितं अपाग्मुरसस्य जोरसस्तम्भो गृह्णाम्यत्तमुपय महेतोऽसीन्द्राय त्वाजुष्टं गृह्णाम्येकतेजो निरिन्द्राय त्वाजुष्टतमम्। सिद्धिबुद्धि श्रीमन्महागणाधिपतये नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्तेन शुद्धोदक स्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। ततः मिलित पंचामृत स्नानम, अब सभी प्रकार के मिक्स किए हुए पंचामृत से भगवान को स्नान कराएंगे सारा। ओम पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चधासु देशे भवत्सरित। पयोदधि घृतं चैव मधुश्च शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम्। ओम भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन्महागणाधिपतये नमः। मिलित पंचामृत स्नानं समर्पयामि। स्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। चंदन के जल से स्नान कराया जाएगा। ओम गंधर्वस्वाभ्य विश्वावसुः परिदधातु विश्वस्यारिष्ट्यै यजमानस्य परिधिरस्य निरीड ईडिताः। ओम भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन्महागणाधिपतये नमः। गंधोदक स्नानं समर्पयामि। गन्धोदकस्नानं शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। ततः उद्वर्तन स्नानम, भगवान को हल्दी के जल से स्नान कराया जाएगा। उद्वर्तन के निमित्त भगवान को पीठी कराने के लिए। ओम अग्गोषुनाते ते अघोषो मृज्यतां बरुगा बरुः गन्धस्ते सोममवतु मदाय रसो अच्युताः। ओम भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन्महागणाधिपतये नमः। गंध उद्वर्तन स्नानं समर्पयामि। उद्वर्तन स्नानान्तेन शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। तथा च सुवासितोदक स्नानम। ओम, अब जो भगवान का अभिषेक करेंगे प्रेम पूर्वक दूध की धारा से। ओम प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्त्या स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं वरम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। सर्वेकां वा एकवेदानागुरोजत्सां सर्वेकामेवैनमेतद्वेदानागुरुसेनाभिखिञ्चति। अमृताभिषेकोऽस्तु, शान्तिः पुष्टिस्तुष्टिश्चास्तु। अस्ताश्येताक्षो रुद्राय पशुपतये अवलिप्ता रौद्रनभो रूपाः पार्जन्याः। नाही झाली ती ही 000. गणपती तुझे का? गणपती म्हणजे भगवान को शुद्ध स्नान कराया है। शुद्ध स्नान कराने के बाद में भगवान को वस्त्र भेंट करेंगे। ओम जुवा जुवा प्रेतागात्सं श्रेयान् भवति जायमानः तन्धीरासमयं ते स्वाद्यो मनसा देवयन्ताः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रोपवस्त्रान्ते आचमनीयञ्जलं समर्पयामि। यज्ञोपवीतम। भगवान को जनेऊ भेंट करेंगे। वस्त्र के बाद में उपवीत। ओम जुवा सुवासा प्रेतागात्सं श्रेयान् भवति जायमानः तन्धीरासगमनं ते स्वाद्यो मनसा देवयन्ताः। ओम भूर्भुवः सिद्धिबुद्धि सहित श्रीमन् महागणाधिपतये नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयञ्जलं समर्पयामि। भगवान को चंदन का तिलक लगाएंगे। ओम त्वां अङ्गन्धर्वा अगनो स्वामिन्द्र स्वां बृहस्पतिः त्वामोकरे सोमो राजा पिबान्यक्ष्मादमुच्यत। गंधम विलेपयामि। गंधांतरेण कुमकुमम। भगवान को कुमकुम लगाएंगे। ठीक आहे, सुको सुको लिखून सीधा सुको। भगवान को कुमकुम भेंट करेंगे, कुमकुम लगाएंगे। सुको। ओम श्रीश्च ते लक्ष्मीश्च पत्न्यामहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनव्याप्तम् इष्णन्निघानामं मयिघान सर्वलोकं मयिघान। कुमकुमम विलेपयामि। कुमकुमांतरेण अक्षतान्न। भगवान को अक्षत लगाएंगे अलंकार के लिए। ॐ अक्षन्नमे मदन्तशव प्रिया अदुःखद अस्तोखद स्वभानवोग्विपरानविषया मदीजो जान्विन्द्रते हरि। ओम भूर्भुवः सिद्धि बुद्धि सहित श्रीमन् महागणाधिपतये नमः। अलंकरणार्थे अक्षतान समर्पयामि। अक्षत के बाद में भगवान को माला भेंट करेंगे। ओम ओखधीः प्रतिमोदध्वं भुक्वतीः प्रसूवरीः अशवा इव सद्वरिर्भिरुधा पार्ष्णवाः। ओम भूर्भुवः सिद्धि बुद्धि सहित श्रीमन् महागणाधिपतये नमः। पुष्पमालां समर्पयामि। पुष्पम भगवान को पुष्प भेंट करेंगे। ओखधीः प्रतिमोदध्वं भुक्वतीः प्रसूवरीः अश्वा इव सद्वरिर्भिरुधाः पार्ष्णवाः। ओम भूर्भुवः सिद्धि बुद्धि सहित श्रीमन् महागणाधिपतये नमः। पुष्पम समर्पयामि। पुष्पांतरेण दूर्वांकुरान्न। भगवान को दूर्वा अर्पित कर देंगे। ओम कांडा काण्डात् काण्डात् प्ररोहन्ति परुघाः परुगस्परि एवानो दुर्भिर्व्रतनु सहस्रेण शतेन च। ओम भूर्भुवः सिद्धि बुद्धि सहित श्रीमन् महागणाधिपतये नमः। दूर्वांकुरान् समर्पयामि। दूर्वांकुरांतरेण सौभाग्य द्रव्यम। भगवान को सौभाग्य द्रव्य अर्पित करेंगे। अबीर और गुलाल और हल्दी। अबीर से हमारे आयुष्य की वृद्धि होती है। गुलाल से हमारा हमारे परिवारजनों में प्रेम बना रहता है, प्रीति भाव बनता है और हल्दी से हमारा जीवन जो है स्वस्थ रहता है। इसलिए भगवान को यह परिमल द्रव्य जो है अर्पित करेंगे। ओम अहिरिव भोगैः प्रचेतिराहुञ्जाय हेतिं परिबाधमानः हस्तगणो विश्वाभयुनान् विद्वान् पुमान् पुमाग्गुसं परिवाद विश्वतः। ओम भूर्भुवः सिद्धि बुद्धि सहित श्रीमन् महागणाधिपतये नमः। नाना परिमल द्रव्याणि समर्पयामि। धूपम। भगवान को धूप प्रदर्शित करेंगे। गुरुजी जरा दिवाली बत्ती है, दिवाली। दिवाली। ॐ दूरसि दुर्बदुर्बन्धं दुर्बतञ्जोऽस्मान् दुर्बदिदं दुर्बजं वयं दुर्वामः देवानामसद्बन्हितमग्मो सुस्मितमं गभृतमञ्जुष्टतमं देवहूतमं। ओम भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। सुधूपं धूपयामि। धूपांतरेण स्थापित प्रत्यक्ष दीपम भगवान को दीपक बताएंगे। ओम चंद्रमा मनसो जातशक्षोः सूर्यो अजायत श्रोत्राद्वाश्च प्राणश्च मुखाद्गणीरजायत। ओम भूर्भुवः स्वः सिद्धि बुद्धि सहित श्रीमन्महागणाधिपतये नमः। दूर्वाङ्कुरान् दीपं दर्शयामि। दीपांतरेण देवानां स्वस्थाने संस्थाप्य भगवान को यहाँ तक की पूजन के बाद वापस अपने पुनः अपने स्थान पर विराजमान कराएंगे। फिर भगवान को हम नैवेद्य अर्पित करेंगे। दीपक के बाद में भगवान को नैवेद्य अर्पित करना चाहिए। भगवान के सामने पंचमेवे का और मोदक का नैवेद्य धरा है, उसका स्मरण करेंगे। गुरुजी हाथ में जल ले लेंगे। ओम नाभ्या आसीदन्तरिक्षगो श्रेष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाम् अकल्पयन्। ओम भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन् महागणाधिपतये नमो नमः। नैवेद्यं निवेदयामि। अमृतोपस्तरणमसि स्वाहा। ग्रासमुद्रां प्रदर्श्य ओम प्राणाय प्राणाय स्वाहा, उपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। उत्तरापोषणं समर्पयामि। वापिस भगवान को मनुहार के साथ जिमाएंगे। ओम प्राणाय स्वाहा, ओम उपानाय स्वाहा, ओम व्यानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा। ब्रह्मणे नमः। तीन बार जल छोड़ देंगे। हस्त प्रक्षालनार्थे जलम, मुख प्रक्षालनार्थे जलम, मुखे आचमनीयं जलम समर्पयामि। प्रार्थना पूर्वक नमस्कारान् निवेदयामि। भगवान को फल भेंट कराए, फल की भावना करेंगे। ॐ जाः फलिनीर्जा अफला अमुवाजाश्च पुष्पिणीः बृहस्पति प्रसूदास्तानो मुञ्चन् पद्गुंहसः। ओम भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन् महागणाधिपतये नमः। ऋतुकालोद्भव फलानि समर्पयामि। फलांतरेण भगवान को मुख शुद्धि के लिए लौंग, इलायची, पान और सुपारी का भेंट करेंगे। ओम तस्मात् द्रवतस्तुरण्यतः पर्णन्नवेरनुवात् प्रकृतिनः शेन सेमद्रजतो अङ्कसम्परिदग्राम्णः सहोर्जा दरिद्रतः स्वाहा। भूर्भुवः स्वः सिद्धिबुद्धि सहित श्रीमन् महागणाधिपतये नमः। अलंक मुख शुद्ध्यर्थे लवंगादियुक्त तांबूल भेटिकां समर्पयामि। सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मंगल आरती करेंगे कपूर से। रमित्यनेन प्रज्वाल्य नमः इति सम्पूज्य ज्वालामालिन्यै नमः। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मङ्गलं भगवान् विष्णुर्मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। आराटिक्य दीपं भूमौ निधाय जलेन शीतलीकरणं ब्रह्म पुष्पैः देवताभिवन्दनम् कराभ्यां हस्ताभ्यां देवानां अभिवन्दनम् स्वात्मकल्याणार्थे आत्मसुखार्थे आत्माभिवन्दनम् हस्ते मन्त्रपुष्पाञ्जलिं गृहीत्वा ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्तत्र पूर्वे साध्याः सन्ति देवाः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ भूर्भुवः स्वः सिद्धिबुद्धिसहित श्रीमन्महागणाधिपतये नमः। चरणकमलेषु मन्त्रपुष्पाञ्जलिं समर्पयामि। आज प्रेम गुरु प्रार्थना करेंगे। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। मंगल। मङ्गलमूर्ते नमो नमः। महागणपते नमो नमः। प्रार्थना नमस्कारं समर्पयामि। हस्ते जलमादाय। हमने जो जो विविध उपचार एवं पूजन जो किया है, वही भगवान को अर्पण करते हैं और अर्पण करते हुए हमारा भाव होना चाहिए कि जो हम जितना भी जो भगवान के, ईश्वर की जो पूजन अर्चन इत्यादि करते हैं, दान धर्म पुण्य करते हैं, उसको हमेशा छुपा के रखना चाहिए और उसके साथ ही उसका वर्णन अन्य लोगों के सामने नहीं करना चाहिए। दूसरों के सामने अपने किए हुए धर्म का अगर वर्णन करते हैं तो हमारा धर्म, हमारा पुण्य नष्ट होता है। इसलिए हमारे अंतः मन में किसी प्रकार की अहंकार की भावना न उत्पन्न हो। इसलिए इसमें आखिरी में, इस संकल्प के आखिरी में आएगा न मम, यानी कि इसमें मेरा कुछ भी नहीं है। प्रभु गणपति महाराज, जो कुछ भी है वह सभी आपका ही है और मैं भी आपका ही दास हूँ। अनेन यथाकृत यथा मीलित द्रव्य उपचार पूजनाख्येन कर्मणा श्री भगवान सिद्धि बुद्धि सहित श्रीमन्महागणपति देवताः प्रीयतां न मम। तद्गजाननार्पणमस्तु। गणपति बाप्पा मोरया। बोलो गणेश महाराज की जय। सिद्धि विनायक भगवान की जय। तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं भर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि त्वम्। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहितं जदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ ह्रीं नमः, लं नमः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं भर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। स्वाहा। ऋतं वच्मि, सत्यं वच्मि, स्वाहा। ॐ त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधात्तात् सर्वतो मां पाहि पाहि समन्तात्, स्वाहा। त्वं वाङ्मयस्त्वं चिन्मयः, त्वम् आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, स्वाहा। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लेमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति, त्वं भूमिरापो जलो निलो नभः, स्वाहा। त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो। गणादिं पुरोच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुस्थितं तारेण रुद्धम् एतत्तमस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादस्सन्धानं सकहिता सन्धिः, सैषा गणेशविद्या। गणकऋषिः, निचुरुद्गायत्री छन्दः, महागणपतिर्देवता। ॐ गं गणपतये नमः, स्वाहा। वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्, स्वाहा। ॐ एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम्। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतश्च सुख्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। स्वाहा। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये। नमस्ते अस्तु लम्बोदराय, एकदन्ताय, विघ्ननाशिने, शिवसुताय श्रीवरदमूर्तये नमः। स्वाहा। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। स्वाहा। ऋतं वच्मि, सत्यं वच्मि। स्वाहा। अवत्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानूचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। स्वाहा। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। स्वाहा। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लेमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः। स्वाहा। त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सुरों। स्वाहा। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलधरं तारेण रुद्धम् एतत्तमनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादस्सन्धानं, सकहिता सन्धिः, सैषा गणेशविद्या, गणकर्षिः, निचरुद्गायत्री छन्दः, महागणपतिर्देवता। ॐ गं गणपतये नमः। स्वाहा। ॐ एकदन्ताय विद्महे, वक्रतुण्डाय धीमहि, तन्नो दन्तिः प्रचोदयात्। स्वाहा। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतसृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। स्वाहा। नमो इस हवन में किसी भी प्रकार की कोई मन से या वचन से त्रुटि रही हो, तो इसके प्रायश्चित के निमित्त हम व्याहृति होम करेंगे, है ना? ओम भूः स्वाहा, ओम वः स्वाहा, ओम स्वः स्वाहा, ओम भूर्भुवः स्वः स्वाहा, ओम भूः स्वाहा, ओम वः स्वाहा, ओम स्वः स्वाहा, ओम भूर्भुवः स्वः स्वाहा, ओम भूः स्वाहा, ओम वः स्वाहा, ओम स्वः स्वाहा, ओम भूर्भुवः स्वः स्वाहा। अब जो है, हमारे घर में किसी भी प्रकार की कोई बाधा या दोष हो, किसी ऊपरी हवा का कोई दोष हो, तो हम जो है गूगल और जो हवन सामग्री का होम करेंगे। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्, उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। स्वाहा। अब जो है, हमारे द्वारा प्रकट या आंतरिक किसी भी प्रकार के जो हमारे शत्रु हो, तो उन शत्रुओं के बल का क्षय हो। वैसे तो हमारे मन के द्वारा ही उत्पन्न होने वाले शत्रु होते हैं, जैसे कि काम, क्रोध, लोभ, मोह, इस प्रकार के जो शत्रु हैं, उनका शमन हो, इस भावना से हम पीली सरसों का हवन करेंगे। ॐ सजोखा इन्द्रसगणो मरुद्भिः सोमं पिब वृत्रः शूरप्रदवन्न च हि शत्रून् स्वाता भयङ्करणो विश्वतो नः स्वाहा। अब जो है इस कर्म की पूर्ण साफल्यता के लिए सुपारी, पुष्प और दुर्वा से पूर्ण आहुति का होम करेंगे। चलिए अब। प्रथम, द्वितीयः, तृतीयः, चतुर्थः। अरे। ॐ पूर्णादभ्यपरापद सुपूर्णा पुनरापद तस्यैव विकरेण वः इघमूर्जग्मु शतक्रतो स्वाहा। प्रक्षेपः। ॐ वसोः पवित्रमसि शतधारं, वसोः पवित्रमसि सहस्रधारं, देवस्वा सविता पुनातु वसोः पवित्रेण शतधारेण स्वाकामधुक्षाः। संपूर्ण हुआ। सभी यजमान बंधुओं की, जो वैदिक क्लिक के द्वारा इस ऑनलाइन पूजा के माध्यम से जुड़े हैं, उनकी भगवान महागणपति मनोकामना पूर्ण करें और उन सभी श्रद्धालुओं के ऊपर अपना आशीर्वाद बनाए रखें। भगवान गणपति बप्पा मोरया। मंगल मूर्ति मोरया। श्री गजानंद भगवान की। जय।